ओं भूः ओं भुवः ओं स्वः ओं सहृदयं साम्मनस्यमविद्वेषं कृणोमि वः अन्यो अन्यमभिहर्यत वत्सञ्जातमिवाज्ञा नमो रुद्रेभ्यो ये दिव्येषां वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो यश्च नो द्वेष्टि तं वोजम्भे दधामि ओं सहृदयं साम्मनस्यमविद्वेषं कृणोमि वः अन्यो अन्यमभिहर्यत वत्सञ्जातमिवाज्ञा ओं स्वः ओं भुवः ओं भूः ओं स्वाहा ओं भूः ओं भुवः ओं स्वः ओं सहृदयं साम्मनस्यमविद्वेषं कृणोमि वः अन्यो अन्यमभिहर्यत वत्सञ्जातमिवाज्ञा ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओं सहृदयं साम्मनस्यमविद्वेषं कृणोमि वः अन्यो अन्यमभि